सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चित् महाराजः आसीत्। तस्य किञ्चित् व्यसनम् आसीत् यत् सः यदा कदापि काव्यं श्रोतुम् इच्छति स्म। यदा तादृशी इच्छा भवति तदा पुरतः यः दृश्यते तमेव सः आदिशति स्म काव्यं रचयित्वा श्रावयतु इति। बहवः काव्यरचनं श्रुत्वा ततः पारितोषिकानि प्राप्नुवन्ति स्म। परन्तु ये काव्यरचने असमर्थाः भवन्ति ते महाराजेन दण्ड्यन्ते स्म अपि। एकदा महाराजः विहारार्थम् उद्यानं गतवान्। तस्मिन् समये तस्य मनसि काव्यश्रवणस्य इच्छा उत्पन्ना। झटिति सः तत्र कार्यं कुर्वन्तम् उद्यानपालकम् एव आदिष्टवान् काव्यरचनं कृत्वा श्रावयतु इति। उद्यानपालकः जानाति स्म यत् इदानीं किमपि यदि न श्रावयामि तर्हि महाराजस्य कोपस्य भाजनं भवामि इति। अनुचनं सः एकं पद्यं रचयित्वा श्रावितवान्। तत् न कस्मै अपि दत्तं। यत् भगवता भवते दत्तं न तत् केनापि भवते दत्तं यत् भवता मह्यं दत्तम् इति। पद्ये विद्यमानां स्वस्तुति ज्ञात्वा प्रसन्नः महाराजः उद्यानपालकम् उक्तवान्, मनोभिलषितं याचतु दास्यामि इति। तदा उद्यानपालकः 1,000 सुवर्णनाणकानि याचितवान्। तत् श्रुत्वा महाराजः उक्तवान्, एतत् तु अधिकम् अभवत्, किञ्चित् न्यूनं याचतु इति। अनुचनमेव उद्यानपालकः तर्हि 1 नाणकं ददातु इति अवदत्। महाराजः आश्चर्यचकितः। सः पृष्टवान्, 1,000 नाणकानाम् 1 नाणकस्य च मध्ये महदन्तरम् अस्ति। किमर्थं तन्मध्ये एकां संख्यां न उक्तवान् इति। तदा उद्यानपालकः उक्तवान्, महाराज, मया अधुना पुत्र्याः विवाहः करणीयः अस्ति। तदर्थं मम धनस्य आवश्यकता अस्ति। प्रथमवारम् अहं भवतः स्थानं, पात्रतां, व्यक्तित्वं च दृष्ट्वा पुत्र्याः विवाहार्थमपि सहायं भवतु इति मत्वा 1,000 नाणकानि याचितवान्। यदा भवान् न्यूनं याचतु इति उक्तवान् तदा तु अहं मम स्थानं, पात्रतां च परिगणय्य 1 नाणकं याचितवान्। दानं स्वीकरणं च स्थानानुगुणं, पात्रादनुगुणं च भवति खलु इति। उद्यानपालकस्य वचनं श्रुत्वा महाराजः लज्जितः अभवत्। सः तस्मै स्वस्थान, व्यक्तित्व, पात्रात् अनुगुणं 1,000 सुवर्णनाणकानि एव दत्तवान्।